श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः श्रीभगवानुवाच इदं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्तितं प्राहु क्षेत्रज्ञ इति तद्विदः ॐ श्री तालवीशाखि रावत श्रीपरमात्मने नमः श्रीमद्भगवद्गीता मामिद वामेद श्रीमद्भगवद्गीता అథ దోధ్యాయ అథ మహాప్రాణక్షము థ దాని మీద ఆఘాత అథత్రయోదశో తాళవ్య షో దీర్ఘముతో దాని మీద ఆఘాత పక్కన సంయుక్తాక్షము మహాప్రాణముతో వచ్చినది కాబట్టి షోకి దా కలిపి షోద్ అని ముందు పలికి తర్వాత महाप्राण अक्षमद्धा की आवत्ततो ध्यायह अथत्रयो दशोध्ययह श्री भगवानुवाच इदं शरीरं कौन्तेय इदं शरीरं तलविषतो शरीरं अनुस्वारम अंगोच्चारिना कौन्तेय का औत्वमतो दान्मीद आघात कौन्तेय य ह्रस्वमु कौन्तेय तर्वात संयुक्ताक्षं यामीद आघात पलकुरं कौन्तेय क्षेत्रमित्यभिधीयते क्षेत्रमित्यभि क्षेमिद मेमीद आघात क्षेत्रमित्यभिधीयते एतद्यो एतद्यो तामी यातो या एतद्यो... एकलव्यालेद्योत्ति द्विद्वाक्षं ताकितावत् वेत्ति चरण विसर्ग तर्गत क्षे उन्न అపవాద నియమానుసారము ప్రాహు తర్వాత విసర్గ ఉచ్చారణ శ్వాస హు అని పూర్తిగా చేసి ्रार्जुन सति तद्विदः ब्रह्मक्षेत्रज्ञ इति तद्विदः पूर्ति श्लोकम् ॐ तत्सृद्धि भगवान् भगवजगीतासु इदम् शरीरम् कान्ते यत् क्षेत्रमित्यभिधीयते तत्सदिते तो भगवदितासु क्षेत्र विद्यायाय